अथैकोनचत्वारिंशः सर्गः। इति ब्रुवाणम् सुग्रीवम् रामो धर्मभृताम् वरः बाहुभ्याम् सम्परिष्वज्य प्रत्युवाच कृताञ्जलिम्। यदिन्द्रो वर्षते वर्षम् न तच्चित्रम् भविष्यति। आदित्योऽसौ सहस्रांशुः कुर्याद्वितिमिरम् नभः। चन्द्रमा रजनीम् कुर्यात् प्रभया सौम्य निर्मला। त्वद्विधो वापि मित्राणाम् प्रीतिम् कुर्यात् परन्तप। एवम् त्वयि न तच्चित्रम् भवेद्यत्सौम्यशोभनम्। जानाम्यहम् त्वाम् सुग्रीव सततम् प्रियवादिनम्। त्वत्सनाथः सखे सङ्ख्ये जेतास्मि सकला नरीन्। त्वमेव मे सुहृन्मित्रम् साहाय्यम् कर्तुमर्हसि। जहारात्मविनाशाय मैथिलीम् राक्षसाधमः। वञ्चयित्वा तु पौलोमी मनुह्लादो यथा शची। न चिरात्तम् वधिष्यामि रावणम् निशितैः शरैः। पौलोम्याः पितरम् दृप्तम् शतक्रतुरिवारिह। एतस्मिन्नन्तरे चैव रजः समभिवर्तत। उष्णतीव्राम् सहस्रांशोश्चादयद्गगने प्रभा। दिशः पर्याकुलाश्चासंस्तमसा तेन दूषिताः। चचाल च मही सर्वा सशैलवनकानना। ततो नगेन्द्रसङ्काशैस्तीक्ष्णदंष्ट्रैर्महाबलैः। कृत्स्ना सञ्छादिता भूमिरसङ्ख्येयैः प्लवङ्गमैः। निमेषान्तरमात्रेण ततस्तैर्हरियूथपैः। कोटिशतपरिवारैर्वानरैर्हरियूथपैः। नादेयैः पार्वतेयैश्च सामुद्रैश्च महाबलैः। हरिभिर्मेघनिर्ह्रादैरण्यैश्च वनवासिभिः। तरुणादित्यवर्णैश्च शशिगौरैश्च वानरैः। पद्मकेसरवर्णैश्च श्वेतैर्हेमकृतालयैः। कोटिसहस्रैर्दशभिः श्रीमान् परिवृतस्तदा। वीरः शतबलिर्नाम वानरः प्रत्यदृश्यत। ततः काञ्चन शैलाभस्ताराया वीर्यवान् पिता। अनेकैर्बहुसाहस्रैः कोटिभिः प्रत्यदृश्यत। तथा परेण कोटीनाम् सहस्रेण समन्वितः। पिता रुमायाः सम्प्राप्तः सुग्रीवश्वशुरो विभुः। पद्मकेसरसङ्काशस्तरुणार्कनिभाननः। बुद्धिमान् वानरश्रेष्ठः सर्ववानरसत्तमः। अनेकैर्बहुसाहस्रैर्वानराणाम् समन्वितः। पिता हनुमतः श्रीमान् केसरी प्रत्यदृश्यत। गोलाङ्गूलमहाराजो गवाक्षो भीमविक्रमः। वृतः कोटिसहस्रेण वानराणामदृश्यत। वृक्षाणाम् भीमवेगानाम् धूम्रः शत्रुनिबर्हणः। वृतः कोटिसहस्राभ्याम् द्वाभ्याम् समभिवर्तत। महाचलनिभैर्घोरैः पनसो नाम यूथपः। आजगाम महावीर्यस्तिसृभिः कोटिभिर्वृतः। नीलाञ्जनचयाकारो नीलो नामैष यूथपः। अदृश्यत महाकायः कोटिभिर्दशभिर्वृतः। ततः काञ्चन शैलाभो गवयो नाम यूथपः। आजगाम महावीर्यः कोटिभिः पञ्चभिर्वृतः। दरीमुखश्च बलवान् यूथपोऽभ्याययौ तदा। वृतः कोटिसहस्रेण सुग्रीवम् समवस्थितः। मैन्दश्च द्विविदश्चोभावश्विपुत्रौ महाबलौ। कोटिकोटिसहस्रेण वानराणामदृश्यत। गजश्च बलवान् वीरस्तिसृभिः कोटिभिर्वृतः। आजगाम महातेजाः सुग्रीवस्य समीपतः। वृक्षराजो महातेजा जाम्बवान्नाम नामतः। कोटिभिर्दशभिर्व्याप्तः सुग्रीवस्य वशे स्थितः। रुमणो नाम तेजस्वी विक्रान्तैर्वानरैर्वृतः। आगतो बलवांस्तूर्णम् कोटिशतसमावृतः। ततः कोटिसहस्राणाम् सहस्रेण शतेन च। पृष्ठतोऽनुगतः प्राप्तो हरिभिर्गन्धमादनः। ततः पद्मसहस्रेण वृतः शङ्कुशतेन च। युवराजोऽङ्गदः प्राप्तः पितुस्तुल्यपराक्रमः।
ततस्ताराद्युतिस्तारो हरिभिर्भीमविक्रमैः पञ्चभिर्हरिकोटिभिर्दूरतः पर्यदृश्यत इन्द्रजानुः कपिर्वीरो यूथपः प्रत्यदृश्यत एकादशानाम् कोटीनामीश्वरस्तैश्च संवृतः ततो रम्भस्त्वनुप्राप्तस्तरुणादित्यसन्निभः अयुतेन वृतश्चैव सहस्रेण शतेन च ततो यूथपतिर्वीरो दुर्मुखो नाम वानरः प्रत्यदृश्यत कोटीभ्याम् द्वाभ्याम् परिवृतो बली कैलासशिखराकारैर्वानरैर्भीमविक्रमैः वृतः कोटिसहस्रेण हनुमान् प्रत्यदृश्यत नलश्चापि महावीर्यः संवृतो द्रुमवासिभिः कोटिशतेन सम्प्राप्तः सहस्रेण शतेन च ततो दधिमुखः श्रीमान् कोटिभिर्दशभिर्वृतः सम्प्राप्तोऽभिनधंस्तस्य सुग्रीवस्य महात्मनः शरभः कुमुदो वह्निर्वानरो रम्भ एव च एते चान्ये च बहवो वानराः कामरूपिणः आवृत्य पृथिवीम् सर्वाम् पर्वतांश्च वनानि च यूथपाः समनुप्राप्ता येषाम् सङ्ख्या न विद्यते आगताश्च निविष्टाश्च पृथिव्याम् सर्ववानराः आप्लवन्तः प्लवन्तश्च गर्जन्तश्च प्लवङ्गमाः अभ्यवर्तन्त सुग्रीवम् सूर्यमभ्रगणा इव कुर्वाणा बहुशब्दांश्च प्रकृष्टा बाहुशालिनः शिरोभिर्वानरेन्द्राय सुग्रीवाय न्यवेदयन् अपरे वानरश्रेष्ठाः सङ्गम्य च यथोचितम् सुग्रीवेण समागम्य स्थिताः प्राञ्जलयस्तदा सुग्रीवस्त्वरितो रामे सर्वांस्तान् वानरर्षभान् निवेदयित्वा धर्मज्ञः स्थितः प्राञ्जलिरब्रवीत् यथा सुखम् पर्वत निर्झरेषु वनेषु सर्वेषु च वानरेन्द्राः निवेशयित्वा विधिवद्बलानि बलम् बलज्ञः प्रतिपत्तुमीष्टे इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 39 सर्गः।